नमस्सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः समारोपसमारोहे सर्वेषां स्वागतम्। आरम्भे अस्यैव वर्गस्य छात्रा श्रीमती सन्ध्या भगिनी गुरुस्तुतिम् एकां गायति। सन्ध्या भगिनी। नमस्सर्वेभ्यः। गुरुलेख एटुवंटि गुणिके गुरुलेख एटुवंटि गुणिके తెలియకపోదు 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 కరుకైన హృద్రోగ కరుకైన హృద్రోగ గహనమున కోటను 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 సద్గురులేఖ ఎటువంటి గుణికి తెలియకపోదు गुरुलेख एटुवंटि गुणिके తెలియకపోదు तनुगु सुत धन दारदायादि बांधवुनु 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 जनिंచి చెదరు జాలిని కరుణతో
జనించి చెదరు జాలిని కరుణతో మనసునంటకసేయు మందనుచు మనసునంటకసేయు మందనుచు మనసునంటకసేయు మందనుచు మనసునంటకసేయు మందనుచు తత్వబోధన చేసి తత్వ బోధన చేసి కాపాడు తత్వ బోధన చేసి కాపాడు తత్వ బోధన చేసి కాపాడు త్యాగరాజాతుడకు తత్వ బోధన చేసి కాపాడు త్యాగరాజాతుడకు గురులేకయటువంటి గుడికి తత్వబోధన చేసి కాపాడు త్యాగరాజాతుడకు గురులేకయటువంటి గుడికి తెలియగపోదు గురులేకయటువంటి గుడికి తెలియగపోదు గురులేకయటువంటి గుడికి తెలియగపోదు గురులేకయటువంటి గుడికి తెలియగ పోదు बहवः धन्यवादाः सन्ध्या भगिनी। गुरुविषयिणी इयं स्तुतिः त्यागराजमहास्वामिनां कृतिः यत्र तैः उच्यते गुरोः अनुग्रहं विना कुत्रापि ज्ञानं तत्त्वबोधः नैव सिद्ध्यति इति। विशिष्य यदा वयं शास्त्राध्ययने प्रवृत्ताः स्मः तदा तु गुर्वनुग्रहः निश्चयेन अत्यन्तम् अपेक्षितः। बहवः धन्यवादाः सन्ध्या भगिनी। सन्ध्या भगिनी तु अत्युत्तमा गायिका एवमेव वयलिन् अपि वादयति। अस्माकं लघुकौमुदी वर्गे एव सापि अध्ययनं कृतवती। धन्यवादाः भगिनी। तयैव थैंक यू। गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। ॐ नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या सम्प्रदायकर्तृभ्यो नमो महद्भ्यो नमो गुरुभ्यः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। लघुसिद्धान्तकौमुद्याः पञ्चसन्ध्यन्तभागस्य यः प्रक्रमः आसीत् तस्य अद्य समारोहः। तत्र अस्मान् आशीर्भिः अनुग्रहीतुम् उपस्थिताः सन्ति विद्यानिधि KS
कण्णन् महाभागाः मम गुरवः इति मम भाग्यं। तेषां हार्दं स्वागतं व्याहरामि। अत्र अन्ये ये उपस्थिताः मम गुरवः, सहोद्योगिनः, तथैव प्रियाः छात्राः, सर्वेषां स्वागतं व्याहरामि। आदौ किञ्चिदिव अस्माभिः आगतस्य मार्गस्य सिंहावलोकनं कुर्मः। यद्यपि शास्त्रपथे अस्माभिः प्रथमं पदमेव न्यस्तमस्ति, तथापि तत्पदम् अग्रे प्रयाणं साधयति इत्यतः बहु मुख्यं भवति। कया दिशा अस्माभिः आगतमस्ति, अग्रे कुत्र गन्तव्यम् इति ज्ञातुं किञ्चित् मार्गावलोकनं तु करणीयमेव भवति। अस्य आरम्भः यदि स्मरन्ति, गतवर्षे 2020 and very coincidentally 9th August अद्यापि स एव दिनाङ्कः। तस्मिन्नेव दिने प्रवेशपरीक्षा आसीत्। ततः आगस्ट् मासस्य 24 दिनाङ्के अस्माभिः पाठाः आरब्धाः अस्य प्रक्रमस्य। मार्च् मासस्य अन्ते मध्यपरीक्षा आसीत्। मध्ये मध्ये अन्याः अपि परीक्षाः आसन्, किन्तु मिड् टर्म् एक्साम् इति दृष्ट्या तदा कृतम्। अद्य एकं सम्पूर्णं वर्षम् अतीत्य अस्माभिः अस्य प्रक्रमस्य समारोहः क्रियमाणः अस्ति। किन्तु इदं तु प्रयाणस्य समाप्तिः नैव भवति। अस्मिन्नपि प्रक्रमे अग्रे अन्तिमपरीक्षा तु अस्त्येव। ततोपि अग्रे सर्वे वयम् अस्मिन् शास्त्रमार्गे अस्माकं प्रयाणम् अनुवर्तयामः इति विश्वसिमि। एकेन वर्षेण अस्माभिः किम् अधीतम् इति किञ्चित् अवलोकयामः चेत्, लघुसिद्धान्तकौमुद्याः आदौ 4 प्रकरणानि अध्ययनस्य लक्ष्यम् आसन्। संज्ञाप्रकरणं, ततः अच्सन्धिः, हल्सन्धिः एवं विसर्गसन्धिः इति। एतेषां प्रकरणानां 6 अध्यायैः विभज्य अस्माभिः अध्ययनं कृतम्। अध्ययनसौकर्यार्थं 8 अध्यायाः कल्पिताः। तत्र आहत्य 74 पाठाः आसन्। तेन सह 34 अभ्यासवर्गाः। प्रतिवर्गम् अभ्यासः आसीत्। तस्य उत्तराणां चर्चार्थं अभ्यासवर्गः पृथक् कृतः। मध्ये 4 लघुपरीक्षाः आसन्। पुनश्च मध्यपरीक्षा यत्र लेखनम् एवं मल्टिपल् चाय्स् असेस्मेण्ट् इति द्वयमपि कृतमस्ति। तत्र किञ्चित् स्टाटिस्टिक्स् रूपेण पश्यामः चेत्, आदौ प्रवेशपरीक्षायां 700 छात्राः पञ्जीकरणं कृतवन्तः। तेषु 500 परीक्षां लिखितवन्तः, येषु अस्माभिः कट् आफ् इति कृतं, यत्र प्रायः 400 छात्राः अध्ययनार्थं चिताः। इदं शास्त्राध्ययनं भवति। प्रायः इदानीं प्रवेशपरीक्षायाः अपेक्षा का इति सर्वैः ज्ञातं स्यात्। यदि पूर्वसिद्धता नास्ति, तदा तु शास्त्राध्ययनं महते क्लेशाय कल्पते इति कारणेनैव अस्माभिः तथा निर्दिष्टं। तत्र 400 छात्राः उत्तीर्णाः प्रवेशं प्राप्तवन्तः।
आदौ प्रायः 300 छात्राः वर्गे आसन्. Towards the end, 150 to 170 was the regular attendance for live classes. किन्तु बहवः समयानुकूल्यं मनसि निधाय मुद्रणं दृष्ट्वा अपि अध्ययनम् अनुवर्तितवन्तः. एतावता परीक्षासु सर्वासु भागम् ऊढ्वा तत्र सम्यक् अङ्कान् प्राप्य 14,200 छात्राः अधीयानाः सन्ति. So there have been around 214 students who have written almost all the intermediate assessments and have scored well enough. So I hope all of you will also stay with it with the final exam and continue to the next level. So this is just a very brief idea to know some interesting facts about the students who are taking part. So the youngest student, at least when we started, he was about 15 years, and we have the oldest at 90 years, Lakshmikantan Mahodayah. Tasya utsahah अद्यापि मयि लज्जां जनयति. अस्मिन् वयसि सः सर्वासु परीक्षासु भागम् ऊढवान्. With his age and the technical limitations, he has taken part in the online assessments and is a very regular attendee. Tatra prayena, so this is the age distribution. As we see, a majority are between the age of 40 and 60, but we have a very significant number above 60 also. So all of them are elders whose work ethic and enthusiasm is truly very inspiring for all of us. So tatra Bharatatah 156 छात्राः, USA, UAE, Canada, Singapore एवमेव अन्येभ्यः देशेभ्यः अपि सन्ति अस्मिन् वर्गे भागग्राहिणः. तेषु 115 छात्राः प्रथमवारं पाणिनीय पद्धत्या अध्ययनं कुर्वन्ति. So more than half the class are those who are studying Paninian grammar for the first time. So we also have some who have studied it to some extent earlier, and a few, around 15 to 16 people who have studied advanced texts also, but are attending for revision and for clarification of concepts. It has been personally a very satisfying and fulfilling course for me, with the enthusiasm of the students and very active participation. Tatra उत्तरदाने अभ्यासवर्गे एवमेव वर्गेषु अपि सम्यक् अधीत्य पुनः तद्विषये प्रश्नान् पृष्ट्वा ममापि तदा एव प्रेरणा अधिका भवति. So it always inspires to go deeper or to tell more when the students' response is so enthusiastic. So it has been a very, as I said, a very fulfilling course. किन्तु अत्र मम कर्तव्यम् अहम् आदौ निर्वोढुमिच्छामि, यत्र कृतज्ञता मया निवेदनीया. विशिष्य अस्मिन् प्रक्रमे बहवः सन्ति तादृशाः येषां साहाय्यं विना मया इदं नैव कर्तुं शक्यम् अभविष्यत्. तत्र आदौ कार्तज्ञं तु गुरूणां भवति. यथा भगिन्या अद्यैव गीतं, यथा अस्माभिः पुनः पुनः उच्यते, गुरुरेव गतिः. माता विदुषी अनन्तलक्ष्मीः, माता विजयलक्ष्मीः एवं माता पुष्पा दीक्षिता, एताः तिस्रः I don't know how to express, because without them I would be nowhere in Sanskrit or with Vyakarana. So Anantalakshmi Matra, tatra adau बाल्ये संस्कृतम् अध्यापितं, तेन सह
जीवनं कथं यापनीयम् इति अद्यापि सा वस्तुरीत्या माता इत्येव अस्माभिः सर्वदा सम्बोध्यते। सा तु पुत्री इव पदे पदे मार्गदर्शनं करोति। माता विजयलक्ष्मीः, तस्याः निकटे एव मया व्याकरणस्य बालपाठः समग्रा सिद्धान्तकौमुदी अधीता। अग्रे किम् अध्येतव्यं, कथम् अग्रे प्रवर्तनीयम् इत्यत्रापि मार्गदर्शनं तयैव कृतम्। पुष्पा दीक्षिता मातुः समीपे अधिकम् अध्येतुं मम अवसरः न लब्धः, तथापि यावदधीतं तत्र नूतना काचित् दृष्टिः शास्त्रस्य विषये मया लब्धा, येनैव कारणेन it led to a much better appreciation of the structure of Paninian system. I am immensely grateful to all these three. So as I have put, they are all great scholars, but beyond that, the first adjective to all of them is Mata. They have all blessed me with the affection, with the guidance, with the everything of a mother at every step. So प्रातस्मरणीयाः मम एताः तिस्रः। यदि मया किञ्चित् पाठनम् इति क्रियते तासाम् अनुग्रहेणैव क्रियते, अतः तासां त्रयाणामपि मम प्रणामाञ्जलिं समर्पयामि। एवमेव शास्त्रगुरवः तत्र शृङ्गगिरौ विद्यापीठे यत्र मया शास्त्रग्रन्थाः अधीताः, सर्वेपि उत्कृष्टाः विद्वांसः, चन्द्रशेखरमट्टमहाभागाः, पद्मनाभमहाभागाः, मूर्तिमहाभागाः। तत्र शास्त्रस्य गाधता कीदृशी इति तेषां सम्पर्कादेव किञ्चिदिव ज्ञातम्। So at every step I take in Vyakarana, I am completely indebted to these great scholars. यत् पाठनं क्रियते तत्र तु तत्र किञ्चित् सुभाषितमस्ति, कर्ता कारयिता चैव प्रेरकश्चानुमोदकः, सुकृते दुष्कृते चैव चत्वारः समभागिनः इति। तत्र कर्तृत्वं मयि यदि किञ्चिदस्ति तर्हि अन्ये त्रयः अपि अंशाः, कारयिता, प्रेरकः, अनुमोदकः इति एतेषामेव। वेङ्कटमहोदयः, विश्वनाथमहोदयः व्योम संस्थायाः संस्थापकौ, निदेशकौ, and personally my everything, friend, philosopher, guide, mentor, or whatever other adjectives you can take. So in everything I do, they have been rock solid support. So without them, there is no exaggeration at all that none of these would have happened. Starting from my first online class about 10 or 11 years ago till today, every step has been because of them and because of Vyoma. Tatra अधुना तु अस्माकं व्योमपरिवारः अपि वर्धमानः अस्ति। तत्र सर्वेषां सहकारं विना अयं प्रक्रमः नैव अभविष्यत्। अतः तत्रापि मम आधमन्यं तु आजीवनं भवत्येव। विशिष्य अस्मिन् प्रक्रमे शारदा भगिनी वक्तव्यं नास्ति, सर्वे भवन्तः जानन्त्येव। अभ्यास चर्चा वर्गान् अत्यन्तम् उत्साहेन सा चालितवती। आरम्भे तु मम तत्रैव महान् सन्देहः आसीत्, यतोहि पाठनं तु क्रियते किन्तु अभ्यासानाम् उत्तराणि यदि न दीयन्ते, तत्र चर्चा यदि न क्रियते तर्हि शास्त्रे अधीतानाम् अंशानां सम्यक् अवगमनं तु नैव भवति। तत् कथं साधनीयम् इति यदा चिन्तितं तदा तु शारदा भगिनी अत्यन्तम् उत्साहेन सन्तोषेण अङ्गीकृत्य प्रतिसप्ताहं भानुवासरे वर्गं चालितवती। कृतज्ञताः समर्प्यन्ते, यद्यपि मम
छात्रा अस्ति, तथापि तस्याः साहाय्यं विना इदं नैव भविष्यत्। एवमेव सरयू भगिनी, शास्त्रे तस्याः महती गतिः अस्ति। सापि शृङ्गगिरौ राष्ट्रीयसंस्कृतसंस्थाने व्याकरणशास्त्रं सम्यक् अधीत्य अधुना व्योमसंस्थायां मया सह कार्यं करोति. So all the PPTs, the exercise answers and everything, so she prepares with so much of accuracy that I hardly need to take a second look at them. तस्यै अपि धन्यवादाः. एवमेव जानकी भगिनी, अस्माकं प्रतिवर्गम् अपलोड् इति यत् क्रियते, वर्गाणाम् आरोपणं तत्तु तया एव कृतं. So not a single class have I worried about the uploads of the class materials. She has done it with great ownership throughout the course, without which it would have been very difficult for both the students and for us to manage the course. So I'm very grateful to all these three. Along with these, there are many students who have helped me with various things throughout the course. So Prasanna Venkatesh, he used to prepare the slides and the images of the sthana, prayatna, all those things were prepared by him. So Bharati Bhagini Abhyasanam Nirmane Sahayam Kritavati, Shri Priya Vamshi Sudha, Shri Ranjini Bhagini, Shri Lakshmi, Saranga Mahodayah, Sachidananda Mahodayah, Rama Bhagini, Jayadevi Bhagini, Jagadish Mahodayah, सर्वेपि भिन्नेषु कार्येषु केचित्तु प्रोजेक्ट् निर्वहणे साहाय्यं कृतवन्तः. चन्द्रशेखर महोदयः अपि, राघवेन्द्र पुरोहितः, मुरलीधर महोदयश्च, they are maintaining a very good spreadsheet of the various classes with the various links. Sri Hari, Sarita, all of them have helped with various activities of the course. So all the best to all of them. I am very happy with their support and grateful for their support. With this, I would like to introduce our chief guest for today, Vidyanidhi, Professor K.S. Kannan. Kannan Mahabhagah adhuna IIT Madras Samsthayam Humanities and Social Sciences Vibhage saha tatra pradhyapakah asti. So he is a chair professor in the Indian Institute of Technology, Madras. So he is a phenomenal scholar, and I must say I am blessed to have been his student. I know him since a very long time. So he was my Sanskrit teacher in my college, so +1 and +2. But since then, he has been very encouraging at all the different activities we do, and his scholarship has been a huge influence on me. So he has a DLit honored, has been honored with a DLit by the Rashtriya Sanskrit Vidyapitha, now the National Sanskrit University, Tirupati. He has a long work experience. He was in National College, HOD of Sanskrit, where I met him first. He was the former director of Karnataka Sanskrit University. He also worked in the Jain University. He is a prolific writer. He is each of his books is so perfect to every full stop. That is one of the things which I have learned from him. The amount of effort, the dedication he puts into each book and article is an amazing thing. So he has written a lot of books in Sanskrit, English, Kannada. He has prepared several textbooks for the Bangalore University, various levels of Sanskrit works. He has edited. He has given lectures in so many places. He is the academic director of the Swadeshi Indology Conference Series,
and he has been editing the books, the proceedings of the conferences also. And he is a hardcore bibliophile. My daughter identifies their house as the book house, the house with so many books, because she was so impressed. If you go to their house, there's like filled with books, literally, of a very, very wide range of topics. So not just Sanskrit, he is a great scholar in English. He is a trained in science and engineering also. So an extremely well-read scholar, literally a walking encyclopedia, especially with reference to Sanskrit publications. He will know exactly which publication is there for which text. If you ask him any quote, any random verse from Sanskrit, he will know exactly where it is from. So his width of reading and his ability to retain so much of information in his memory is truly spellbinding. Kannan Mahabhagaः वयं नितान्तं कृतज्ञाः यत् भवान् अद्य अत्र आगत्य अस्मान् अनुग्रहीतुम् अङ्गीकृतवान् इति. So I request Professor Kannan to bless us with his words.